त्रिचत्वारिंशः सर्गः गङ्गावतरणं देवदेवे गते तस्मिन् सोऽङ्गुष्ठाग्रनिपीडितां कृत्वा वसुमतीं राम संवत्सरमुपासता ऊर्ध्वबाहुर्निरालम्बो वायुभक्षो निराश्रयः अचलः स्थाणुवत् स्थित्वा रात्रिन्दिवमरिन्दम अथ संवत्सरे पूर्णे सर्वलोकनमस्कृतः उमापतिः पशुपतिराजानमिदमब्रवीत् प्रीतस्तेऽहं नरश्रेष्ठ करिष्यामि तव प्रियं शिरसा धारयिष्यामि शैलराजसुतामहं ततो हैमवती ज्येष्ठा सर्वलोकनमस्कृता तदा सा सुमहद्रूपं कृत्वा वेगं च दुस्सहम् आकाशादापतद्गङ्गा शिवे शिवशिरस्युता अचिन्तयच्छ सा देवी गङ्गा परमदुर्धरा विशाम्यहं हि पातालं स्रोतसा गृह्यशङ्करं तस्यावलेपनं ज्ञात्वा क्रुद्धस्तु भगवान् हरः तिरोभावयितुं बुद्धिं चक्रे त्रिनयनस्तदा सा तस्मिन् पतिता पुण्या पुण्ये रुद्रस्य मूर्धनि हिमवत्प्रतिमे राम जटामण्डलगह्वरे सा कथं छिन्महीं गन्तुं न शक्नोद्यत्नमास्थिता नैव निर्गमनं लेभे जटामण्डलमोहिता तत्रैवाभं भ्रमद्देवी संवत्सरगणान् बहून् तामपश्यन् पुनस्तत्र तपः परममास्थितः स तेन तेषितश्चाभूद्यर्थं रघुनन्दन विससर्ज ततो गङ्गां हरो बिन्दुसरः प्रति तस्यां विसृज्यमानायां सप्तस्रोतां सुजग्निरे ह्लादिनी पावनी चैव नलिनी च तथा परा तिस्रः प्राचीनदिशं जग्मुः गङ्गाः शिवजलाशुभाः सचक्षुः चैव सीता च सिन्धुश्चैव महानदी तिस्रस्त्वेता दिशं जग्मुः प्रतीचीन्तु शुभोदकाः तथैवालकन्नन्दा च विश्रुता लोकपावनी सप्तमी चान्मगात्तासां भगीरथमथो नृपं भगीरथोऽपि राजर्षिर्दिव्यं स्यन्दनमास्थितः प्रायादग्रे महातेजा गङ्गां तं चाप्यनुव्रजत गङ्गानाच्छङ्करश्चिरस्ततो धरणिमागता व्यसर्पतजलं तत्र प्रतिशब्दपुरस्कृतं मात्स्यकच्छपसङ्घैश्च शिंशुमारणगैस्तथा पतद्भिः पतितैश्चान्यैः व्यरोचत वसुन्धरा ततो देवर्षिगन्धर्वा यक्षाः सिद्धगणास्तथा व्यलोकयन्त ते तत्र गङ्गानादां गतां तदा विमानैर्नगराकारैर्हयैर्गजवरैस्तथा पारिप्लवगतैश्चापि देवतास्तत्र निष्ठिताः तमद्भुततमं लोके गङ्गापतनमुत्तमं तिदृक्षवो देवगणाः समेयुः अमितोजसः सम्पतद्भिः सुरगणैस्तेषां चाभरणोजसा शतादित्यमिवा भाति गगनं गतो यदं शिंशुमारोरगणैर्मीनैरपि च जञ्जलैः विद्युद्भिरिव विक्षिप्तैराकाशमभवत्तदा पाण्डरैः सलिलोत्पीडैः कीर्यमाणैः सहस्रधा शारदाभ्रैरिवाकीर्णं गगनं हंससम्प्लवैः क्वचिद् द्रुततरं याति कुटिलं क्वचिदायतं विनतं क्वचिदुद्भूतं क्वचिद्याति शनैश्शनैः सलिलं सलिलेनैव क्वचिदभ्याहतं पुनः मुहुरूर्ध्वपथं गत्वा पपात वसुधातलं तच्छङ्करशिरोभ्रष्टं भ्रष्टं भूमितले पुनः व्यरोचत तदातोऽयं निर्मलं गतकल्मषं तत्र देवर्षिगन्धर्वा वसुधातलवासिनः भवाङ्गपतितं तोयं पवित्रमिति पस्पृशुः शापात् प्रपतिता ये च गङ्गानाद्वसुधातलं कृत्वा तत्राभिषेकं ते बभूवुर्गतकल्मषाः धूतपापाः पुनस्तेन गङ्गातोयेन भास्वता पुनराकाशमाविश्य स्वान्लोकान् प्रतिपेदिरे मुमुदे मुदितो लोकस्तेन तोयेन भास्वता कृताभिषेको गङ्गायां बभूव विगतक्लमः भगीरथोऽपि राजर्षिर्दिव्यं स्यन्दनमास्थितः प्रायादग्रे महातेजास्तं गङ्गा पृष्ठतोन्वगात् देवाः सर्षिगणाः सर्वे दैत्यदानवराक्षसाः गन्धर्वयक्षप्रवराः सकिन्नरमहोरगाः सर्वाश्चाप्सरसो राम भगीरथरथानुगां गङ्गामन्वगमन् प्रीताः सर्वे जलचराश्च ये यतो भगीरथो राजा ततो गङ्गा यशस्विनी जगाम सरितां श्रेष्ठो सर्वपापप्रणाशिनी ततो हि यजमानस्य जह्नोरद्भुतकर्मणः
गङ्गासम्प्लावयामास यज्ञमाटं महात्मनः तस्यावलेपनं ज्ञात्वा क्रुद्धो यज्वातु राघव अपिबच्च जलं सर्वं गङ्गायाः परमाद्भुतं ततो देवाश्च गन्धर्वा ऋषयश्च सुविस्मिताः पूजयन्ति महात्मानं जाह्रं पुरुषसत्तमं गङ्गां चानुनयन्ति स्म दुहितृत्वे महात्मनः ततस्तुष्टो महातेजाः श्रोत्राभ्यामसृजत् पुनः तस्माञ्जुह्रुसुता गङ्गा प्रोच्यते जाह्नवीति च जगाम च पुनर्गङ्गा भगीरथरथानुगा सागरञ्चापि सम्प्राप्ता सा सरित्प्रवरा तदा रसातलमुपागच्छत् सिद्ध्यर्थं तस्य कर्मणः भगीरथोऽपि राजर्षिर्गङ्गामादाय यत्नतः पितामहान् भस्मकृतानपश्यद्दीनचेतनः अथ तद्भस्मना राशिं गङ्गासलिलमुत्तमं प्लावयद्धूतपाप्मानः स्वर्गं प्राप्ता रघुत्तमा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये बालकाण्डे गङ्गावतरणं नाम 43 सर्गः।